नमस्कारः। अद्य ज्योतिषगणितस्य स्नातकोत्तर पाठ्यक्रमेऽस्मिन् भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अद्य वस्तुतः यः खलु पाठः निर्धारितः वर्तते स वर्तते पञ्चमः पाठः आर्यभट्टीयं शिष्याधिवृद्धिदञ्च। अद्य यत् खलु पत्रं निर्धारितं वर्तते तद्वर्तते षोडशपत्रं ज्योतिषशास्त्रस्य इतिहासः स्वशास्त्रीय निबन्धश्च। वस्तुतः यथा वयं जानीमः यत् कस्मिन्नपि कार्ये प्रवृत्तो भवितुम् उद्देश्यानाम् आवश्यकता भवति। उद्देश्यं विना न कोऽपि जनः मूढोऽपि कस्मिन्नपि कार्ये न उद्यतो भविष्यति। तर्हि वयं सुबुद्धाः कथं कस्मिन्नपि कार्ये उद्देश्यं विहाय उद्यतो भविष्यामः। अतः पाठस्यास्य कानिचित् उद्देश्यानि सन्ति येषां ज्ञानं तु पाठस्य अध्ययनात् पूर्वमेव अवश्यमेव कर्तव्यं। वस्तुतः यत् खलु वर्तते प्रथमम् उद्देश्यं तद्वर्तते आचार्य आर्यभट्टस्य परिचयः। अर्थात् यः खलु पाठः पठिष्यति स तु आचार्य आर्यभट्टस्य परिचयप्रतिपादने दक्षः भविष्यति। एवञ्च आर्यभट्टेन सह आर्यभट्टीयग्रन्थस्यापि परिचयप्रतिपादने समर्थो भविष्यति। अनेनैव प्रकारेण आर्यभट्टीयस्य वर्णविषयाणां प्रतिपादनेपि समर्थः भविष्यति। ग्रन्थे वस्तुतः आर्यभट्टीये ग्रन्थे 4 पादाः सन्ति। तेषां पादानामपि ज्ञाने वा तेषां प्रतिपादनेपि यः खलु पाठः पठिष्यति स तु दक्षः भविष्यति। वस्तुतः यथा वयं जानीमः यत् आर्यभट्टः भारतस्य सुविदितः गणकः वर्तते। आर्यभट्टीयसंज्ञकः ग्रन्थः यथा आर्यभट्टस्य सुप्रसिद्धा रचना वर्तते। अस्य अपरा नाम आर्यसिद्धान्तः वर्तते। आर्यसिद्धान्तग्रन्थः अधुना न प्राप्यते। आर्यभट्टः आत्मानं कुसुमपुरनिवासिनं कथयति। अस्य जन्मकालः 398 शकाब्दमासीत्। सः स्वग्रन्थे लिखितवान् षष्ट्यब्दानां षष्ठिर्यदा व्यतीतास्त्रयश्च युगपादाः 3+20 तदेह मम जन्मनोतीताः। अनेनैव प्रकारेण अर्थात् कलियुगस्य षष्ठिवर्षाणां षष्ठ्यावृत्तिः यदा अभवत् 3 युगपादाः द्वापरादियुगाः यदा व्यतीताः अभवन् तदा आर्यभट्टस्य अवस्था 23 वर्षस्य आसीत्। तदनुसारं 21+400 शकाब्दे अस्य अवस्था 23 वर्षमासीत्। अनेन अस्य जन्म तत्र 98+300 शकाब्दे कल्प्यते वा मन्यते च। आर्यभट्टस्य जन्मस्थान प्रसंगे चेत् यदा विचार्यते तदा आर्यभट्टस्य जन्मस्थानं कुसुमपुरं वर्तते। तत्र कुसुमपुरं कुत्र वर्तते अस्मिन् विषये विविधानि मतानि प्राप्यन्ते। केचन विद्वांसाः तं बिहारप्रदेशस्य स्थाने कुसुमपुरे वर्तमाने पटना पाटलिपुत्रे वा जातं कथयन्ति। केचन च दक्षिणभारते केरल-कर्णाटकक्षेत्रयोः सीम्नि स्थिते कुसुमपुरक्षेत्रे आर्यभट्टः उत्पन्नो अभवत् इति कथयन्ति। प्रोफेसर रामचंद्र पाण्डेय महोदयः विविधैः साक्ष्यैः आर्यभट्टं पटनाक्षेत्रस्य कुसुमपुरस्थानेन सह सम्बद्धं करोति। वस्तुतः अत्र 2 आर्यभटौ स्तः। तत्र ज्योतिषशास्त्रे 2 आर्यभटौ जातौ, उभौ गणकौ आस्ताम्। अनयोः प्रथमः आर्यभट्टः 98+300 शकाब्दे जातः। आर्यभट्टीयग्रन्थस्य प्रणयनं कृतवान्। आर्यभट्टः द्वितीयः महासिद्धान्तसंज्ञकग्रन्थस्य प्रणेता आसीत्। अस्मिन् पाठे आर्यभट्टीयग्रन्थस्य कर्ता विचारणीयोऽस्ति। तत्र आर्यभट्टीयस्य प्रसंगे विचार्यते। आर्यभट्टीयग्रन्थः 4 भागेषु विभक्तोऽस्ति। यत् खलु प्रथमः पादः वर्तते गीतिकापादः, गणितपादः, तदनन्तरं कालक्रियापादः, तदनन्तरं गोलपादश्च। पश्यन्तु तावत् आलेख्येऽस्मिन् यत् इदम् आर्यभट्टीयं
चतुषु पादेषु विभक्तम् अस्ति। ग्रन्थोऽयं वा ग्रन्थेऽस्मिन् एकविंशत्यधिक-एकशतं तत्र पदानि सन्ति। अस्य प्रथमपादे 13 श्लोकाः, द्वितीये पादे 33 श्लोकाः, तृतीये पादे 25 श्लोकाः, अन्तिमे पादे च 50 श्लोकाः सन्ति। अर्थात् आर्यभट्टीय ग्रन्थे केन प्रकारेण तत्र सारिणी माध्यमेन अस्य आर्यभट्टीय ग्रन्थस्य श्लोकानां संख्या ज्ञातुं शक्यते, अस्यापि प्रतिपादनम् अस्मिन् आलेखे वर्तते। आर्यभट्टीयस्य चेत् वर्णविषय प्रसंगे यदा विचार्यते तदा आर्यभट्टः स्वग्रन्थस्य विषयवस्तु एवं कथयति। प्रणिपत्यमनैकं सत्यं देवतां परं ब्रह्म आर्यभट्टस्त्रीणि गदति गणितं कालक्रियागोलम्। अर्थात श्लोकेऽस्मिन् ग्रंथकर्ता ब्रह्मांडं परम ब्रह्म च प्रणम्य ग्रंथस्य प्रतिपाद्यं गणितं कालक्रियां गोलज्ञानं च कथयति। तत्र प्राथम्येन गीतिकापादस्य विषये विचार्यते। अस्मिन् पादे 13 श्लोकेषु वर्णसाहाय्येन संख्यानां ज्ञानं केन प्रकारेण करणीयम् इत्यस्य वर्णनं वर्तते। सः अर्थात् आचार्य आर्यभट्टः वर्णैः संख्यालेखनस्य नवीना रीति प्रतिपादयति। सः स्वग्रन्थे लिखति वर्गाक्षराणि वर्गे अवर्गे अवर्गाक्षराणि कात् ङमौयः खद्दिनवके स्वरान्नवर्गे वर्गे नवान्त्यवर्गे वा। तात्पर्यमस्ति यत् कवर्णात् प्रारभ्य वर्गाक्षराणां स्थापनं वर्गस्य स्थाने अवर्गस्य वर्णान् अवर्गस्य स्थाने कुर्यात्। मम वर्णौ यवर्णं भवति। वर्गस्य अवर्गस्य च स्थानस्य नवसंख्यया द्विगुणितं शून्यं प्रकटयति। इयमेव प्रक्रिया नववर्गस्य अन्ते पुनः कुर्यात्। तत्र 1 1 0 0 1 0 0 0 0 1 0 लक्षप्रभृति विषमस्थानं वर्गस्थानं च भवति। 1 0 1 0 0 0 लक्षप्रभृति समस्थानानि अवर्गस्य स्थानानि भवन्ति। इदं सर्वमेव ज्ञातुं शक्यते। पश्यन्तु तावत् क इत्युक्ते 1, ख इत्युक्ते 2, अनेनैव प्रकारेण ग इत्युक्ते 3, घ इत्युक्ते 4, ङ इत्युक्ते 5, च इत्युक्ते 6, छ इत्युक्ते 7, ज इत्युक्ते 8, झ इत्युक्ते 9, ञ इत्युक्ते 10। अनेनैव प्रकारेण न पर्यन्त 20 पर्यन्त संख्यकाः बोधकाः सन्ति। अनेनैव प्रकारेण पवर्गेण अर्थात् प इत्यनेन 21, फ इत्यनेन 22, ब इत्यनेन 23, भ इत्यनेन 24, म इत्यनेन 25 संख्या अनेनैव प्रकारेण ह पर्यन्त शतपर्यन्त संख्या बोध्यते। तत्र अग्रिमे पंक्तौ अकारादेः अर्थात् अ इत्यनेन 1, इ इत्युक्ते 100, उ इत्युक्ते 10, रि इत्युक्तेन 1 0 0 0 0 परिमितम्। अनेनैव प्रकारेण लिरि इत्यनेन प्रकारेण 1 0 0 0 0 0 0 0 0 पर्यन्त संख्या बोध्यते। अनेनैव प्रकारेण ए इत्यनेन 1 0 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 संख्या बोध्यते। अनेनैव प्रकारेण ऐ इत्यनेन 1 0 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 संख्या बोध्यते। अनेनैव प्रकारेण ओ अनेनैव प्रकारेण औ इत्यनेन 1 0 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 संख्या बोध्यते। एतासां संख्यानां वर्णमाध्यमेन प्रयोगम् आर्यभट्टः अस्मिन् सूत्रे कृतवान्। ख्युघ्री इति। खु इत्युक्ते 2 0 0 0 0, यु इत्यनेन 3 0 0 0 0 0, घ्री इत्युक्ते 4 0 0 0 0 0 0। अतः ख्युघ्री इत्यनेन पदेन 4,32,000
परिमितं संख्या अवबोध्यते। एवं अपरं सूत्रं वर्तते ङी शी बुल् श्री अस्य व्याख्या एवं प्राप्यते। ङी इत्युक्ते 500, शी इत्युक्ते 7सहस्र, बु इत्युक्ते 2 3 0 0 0 0। अनेनैव प्रकारेण ऋ इत्यनेन 1 5 0 0 0 0 0 0 0 0 संख्या अवबुध्यते। श्री इत्यनेन 8 2 0 0 0 0 0 0 संख्या बुध्यते। एवं संख्या लेखनस्य दोषोऽपि विद्यते। अस्मिन् एकाक्षरेऽपि यदि त्रुटिः भवेत् तर्हि महती अशुद्धिः भविष्यति। अस्मिन्नेव कवे गणितपादे चेत् विचार्यते तदा अस्मिन् पादे 33 श्लोकाः सन्ति। अत्र अंकगणित, बीजगणित, रेखागणितानां प्रतिपादनं वर्तते। अत्र 33 पद्यानि सन्ति। अर्थात् अस्मिन् अध्याये गणितपादे 33 श्लोकाः सन्ति। एते श्लोकाः स्वकीयगर्भे अंकगणितं, बीजगणितं, रेखागणितं च समाहरन्ति। अस्य पादस्य प्रथमश्लोके ग्रन्थकारः स्वनाम स्थानं च लिखति। अस्य स्थानं कुसुमपुरसंज्ञकं वर्तते, यस्य वर्तमाननाम पाटलिपुत्रं पटना वा वर्तते। द्वितीय श्लोके दशमलव पद्धति वर्णिता। तदनन्तरं वर्ग, वर्गक्षेत्र, घन, घनफल, वर्गमूल, घनमूल प्रभृति विषयाणां प्रतिपादनं प्राप्यते। ऋते च त्रिभुजस्य क्षेत्रफलं, त्रिभुजाकार शंकोः घनफलं, वृत्तस्य क्षेत्रफलं, गोलस्य घनफलं, विषम चतुर्भुज क्षेत्रस्य कर्णसंपातः, क्षेत्रफलं च प्रतिपादित विषयाः सन्ति। विविध क्षेत्राणां क्षेत्रफल प्राप्त्यर्थं नियमाः अपि सन्ति। एकस्मिन् स्थले परिधि वृत्तस्य व्यासः, परिधि व्यासयोः सम्बन्धः, ज्यापरक ज्ञानं, वृत्त त्रिभुज चतुर्भुज निर्माण पद्धति प्राप्यते। समतलस्य ज्ञानं, लंबकस्य प्रयोग विधि, शंकु छायाभ्यां करणज्ञानं, कस्यापि दीपकस्य शंकोः छायया दीपकस्य उच्चता तस्य स्थान ज्ञानादिकं प्रतिपादितमस्ति। शूल्बसूत्रे वर्णितस्य बौधायनस्य प्रमेयः अधुना पाइथागोरस प्रमेयः वर्णितोऽस्ति। पुनश्च श्रेणीगणितं, त्रैराशिक नियमः, बीजगणितादिकं प्राप्यते। संक्षेपेण इदं प्रतिपाद्य विषयम् अधिकृत्य वक्तुं शक्यते यत् पश्यन्तु तावत् यत् केन प्रकारेण संक्षेपेण अस्य प्रतिपादनं कर्तुं शक्यते। तत्र प्रथमे पंक्तौ अस्मिन् आलेखे दशमलव पद्धतिः, वर्गक्षेत्रं, घनक्षेत्रं, घनफलं, वर्गमूलं, घनमूलादयः, त्रिभुज क्षेत्रफलं, त्रिभुजाकार शंकोः घनफलं, वृत्तस्य क्षेत्रफलं, गोलस्य घनफलादिक विषयाः। पुनश्च अग्रिमे पंक्तौ विषम चतुर्भुज क्षेत्रं, विविध क्षेत्राणां क्षेत्रफलादिकम्। अनेनैव प्रकारेण परिधिः, वृत्तस्य अध्ययनं, वृत्त त्रिभुज चतुर्भुजादिकानां निर्माणं, समतलस्य ज्ञानं, लंबकस्य प्रयोगः, शंकु छाया परक ज्ञानम्। अनेनैव प्रकारेण अग्रिमे पंक्तौ प्रमेय ज्ञानं, श्रेणीगणितं, त्रैराशिक नियमः, बीजगणितादिकं प्राप्यन्ते। यः खलु अग्रिमः पादः वर्तते स वर्तते कालक्रियापादः। अस्मिन् पादे 25 श्लोकाः सन्ति। अत्र कालविभागो विवेचितः। अस्य प्रथमश्लोके वर्ष, मास, दिवसादीनां प्रतिपादनमस्ति। केन प्रकारेण? तर्हि पश्यतु। वर्षं 12 मासाः 30 दिवसो भवेत् समासस्तु षष्ठिर्नाड्यो दिवसः षष्ठिस्थो विनाडिका नाडी। अर्थात वर्षे 12 मासाः भवन्ति, मासे 30 दिवसाः भवन्ति, दिवसे षष्ठिनाड्यो भवन्ति, नाड्यां षष्ठी विनाडिकाः भवन्ति। एवमपि सर्वं वक्तुं शक्यते यत् वर्षं वर्षे 12 मासाः एवञ्च मासे 30 दिवसाः, दिवसे षष्ठीनाड्यः, नाड्यां षष्ठीविनाडिकाः भवन्ति। अनेनैव प्रकारेण तत्र ग्रहाणां स्थितिः 15 श्लोके प्राप्यते। केन प्रकारेण? यतः भाना मधः शनैश्चर सुरगुरु भौमार्क शुक्र बुधश्चन्द्राः
तेषामधश्च भूमिर्मेढीभूता मध्यस्था। ग्रहेषु अधः स्थिति अनेनैव प्रकारेण भवति। अर्थात शनिः, शनिः अधः बृहस्पति, तस्मात् भौमः, भौमात् सूर्यः, सूर्यात् शुक्रः, शुक्रात् बुधः, बुधात् चन्द्रः। एतेषाम् अधः भूमिः वर्तते। आचार्य भास्करोऽपि कथ्यते यत् आवृत्तोऽयं क्रमात् चन्द्रः बुधशुक्रार्क भूभुवां गोलैर्जीवार्किभानां च क्रमात् दुर्धोर्धसंस्थितौ। कालमानमस्य ग्रन्थस्य प्रधानविषयोऽस्ति। अत्र कल्पप्रमाणम् अष्टाधिक एकसहस्रमहायुगेन उक्तम्, किन्तु अन्यत्र कल्पप्रमाणम् एकसहस्रमहायुगात्मकं वर्णितम् अस्ति। तत्र पादेऽस्मिन् युगस्य प्रथमार्धकालः उत्सर्पिणीकालः, उत्तरार्धश्च अवसर्पिणीकालः कथितोऽस्ति। एतयोः प्रतिपादनं चन्द्रोच्चम आधारीकृत्य कृतमस्ति। अस्मिन् पादे 10मे श्लोके आर्यभट्टः स्वजन्मकालम् उक्तवान्। अत्रैव चैत्रशुक्लप्रतिपदातः युग वर्ष मासादीनां प्रारम्भः भवति इत्युक्तमस्ति। तदनन्तरं ग्रहाणां गति अपि विवेचिता वर्तते। चेत् गोलपादस्य प्रसंगे यदा विचार्यते तदा आर्यभट्टीय ग्रन्थस्य अन्तिमः पादः गोलपादः वर्तते। पादेऽस्मिन् 50 श्लोकाः सन्ति। अस्य प्रथमश्लोकोऽस्ति मेषादे कन्यान्तं शममुदगमपमण्डलार्धम् अपयातं तौल्यादेर्मीनान्तं शेषार्धं दक्षिणेनैव। तात्पर्यमस्ति यत् मेषस्य आदितः कन्याराशेः अन्तपर्यन्तं सूर्यः उत्तरे मार्गे तिष्ठति, तुलाराशितः मीनराशिपर्यन्तं दक्षिणे तिष्ठति। अनेन ज्ञायते यत् यत् स्थानं यत्र मेषादिः भवति वसन्तबिन्दुः भवति सः, अर्थात् पश्यन्तु तावत् क्षेत्रेऽस्मिन्। अत्र रविमार्गः अर्थात् क्रान्तिवृत्तं वर्तते। तत्र उत्तरदिशि वर्तते, दक्षिणदिशि वर्तते। तत्र मेषराशिः, मीनराशिः, कन्याराशिः, तुलाराशिश्च सन्ति। आर्यभट्टः अग्रिमे द्वितीय श्लोके कथयति यत् ताराग्रहेन्दुपाता भ्रमत्यजस्रमपमण्डलेर्कश्च अर्काच्च मण्डलार्धे भ्रमति तस्मिन् क्षितिजच्छायया। तात्पर्यमस्ति यत् ग्रहाणां पातः पृथिव्याः छाया च रविमार्गे भ्रमतः। चतुर्थे श्लोके सूर्याच्चन्द्रस्य मंगलस्य बुधादीनां स्थितिः कियत् दूरे वर्तते। पंचमे श्लोके उक्तमस्ति यत् धराग्रहाः नक्षत्राणि च यदा सूर्यस्य सम्मुखं समायन्ति तदा तेषाम् अर्धभागं सूर्यस्य प्रभावात् प्रकाशितं भवन्ति, अर्धञ्च शकीया छाया प्रकाशितं न भवति। षष्ठे सप्तमे च श्लोके पृथिवीं परितः जल पावक पवनादीनां विस्तृतिः प्राप्यते। ब्रह्मणः दिवसे पृथिव्याः परिधिः 1 योजन वृद्धिं प्राप्नोति, तस्य रात्रिकाले ह्रासं तदैव भवति। इदम् अष्टमे श्लोके वर्णितं वर्तते। नवम श्लोके भूम्याः गतिः वर्णितमस्ति। यथा अनुलोमगतिर्नौस्थः पश्यत्यचलं विलोमगं यद्वत् अचलानि भानि तद्वत् समपश्चिमगानि लंकायां। तात्पर्यमस्ति यथा प्रवहमाणायां नौकायां स्थितो जनः ततस्थान वृक्षान् विलोमदिशि गच्छतः पश्यति, तथैव लंकातः अर्थात् भूमध्यरेखातः तारकाः पश्चिमं गच्छन्तः प्रतिभान्ति। दशमे श्लोके प्रवहमाणेन पवनेन ग्रहनक्षत्रादिकाः पश्चिमं गच्छन्तः प्रतीयन्ते, उदयम् अस्तञ्च गच्छन्ति। उक्तञ्च उदयास्तमय निमित्तं नित्यं प्रवहेण वायुना क्षिप्तः लंका समपश्चिमगो भपंजरः शग्रहो भ्रमति। अर्थात 11 श्लोके सुमेरु पर्वतस्य विवेचनं, 12 श्लोके कुमेरु यत्र असुराः तिष्ठन्ति निवसन्ति च, सुमेरु यत्र देवाः निवसन्ति वसन्ति च, तेषां विवरणं, बडवानल मुखयोः वर्णनं 13 श्लोके विश्वद्रेखायां 90 अंशस्य अंतराले चतुर्नगराणां विवेचनं,
चतुर्दशे श्लोके लङ्कोज्जयिनयोः अन्तरालं पंचदश श्लोके खगोलस्य अर्धभागात् अपि अल्पदर्शनस्य कारणं षोडश सप्तदश श्लोकयोः ध्रुवक्षेत्रयोः खगोलस्य घूर्णनभावेन दर्शनं शूराशुरादिकानां दिनरात्रिप्रमाणम् अष्टादश श्लोकात् एकविंशति श्लोकेषु खगोलगणितं द्वाविंशत् श्लोकात् त्रयोविंशति श्लोकपर्यन्तं यन्त्राणां वर्णनं चतुर्विंशाद् आरभ्य 33 श्लोकेषु त्रिप्रश्नाधिकारः वर्तते। तत्र 34 आरभ्य 37 श्लोकेषु लंबन दिक्कर्म अयन दिक्कर्म वर्णनम् एवञ्च 37 श्लोकाद् आरभ्य 48 पर्यन्त श्लोकेषु सूर्यचन्द्रयोः ग्रहणं ग्रहतारकादीनां प्रतिपादनं च प्राप्यते। 49 श्लोकयोः ग्रन्थस्य प्रशस्तिः वर्तते। एवं ग्रन्थः सर्वं ज्योतिषीय सिद्धान्तान् प्रतिपादयति। अनेनैव प्रकारेण आर्यभट्टस्य ज्योतिषशास्त्रे सिद्धहस्तत्वं प्रतिभाति। अग्रिमे पंक्तौ चेत् शिष्याधिवृद्धितन्त्रस्य प्रसंगे यदा विचार्यते तदा शिष्याधिवृद्धितन्त्रं ज्योतिषशास्त्रस्य ग्रन्थोऽस्ति। अस्य रचनाकारः आचार्य लल्लोऽस्ति। लल्लाचार्यः भट्टदीपिकाकारस्य परमाधीश्वरस्य मतानुसारम् आर्यभट्टस्य शिष्यः समानवयस्कश्च आसीत्। किन्तु अस्मिन् श्लोके अस्य मतस्य पुष्टिः न भवति। केन प्रकारेण विज्ञाय शास्त्र मलमार्धभटप्रणीतं तन्त्राणि यद्यपि कृतानि तदीय शिष्यैः कर्मक्रमो न खलु सम्यग् दुदीरितस्तैः कर्म ब्रवीम्यहमतः कर्मसस्तु सूक्तम्। अर्थात् इत्यनेन ज्ञायते यत् लल्लाचार्यात् पूर्वमपि आर्यभटस्य मतं गृहीत्वा बहूनि तन्त्राणि रचितानि आसन्। इदं तयोः समकालिकत्वे सति सम्भवं नास्ति। लल्लाचार्यः यदि आर्यभट्टस्य शिष्यो भवेत् तर्हि तस्य शिष्येन कार्यक्रमो न सम्यक् प्रकारेण उक्तो भवेत्। न स्वस्य तीर्थस्य निन्दां कुर्यात् इति कथनेन तस्य आर्यभट्टस्य शिष्यत्वं न सिद्धं भवति। अपि च यदि लल्लाचार्यः आर्यभट्टस्य शिष्यो भवेत् तदा आर्यभट्टस्य भूभ्रमणसिद्धान्तस्य प्राणेनेति सा च भूः इत्यस्य विरोधे एवं न कथयेत्। यदि वा भ्रमति क्षमा तदा स्वकुलायां कथमाप्नुयुः खगाः। अर्थात यदि पृथ्वी भ्रमति तदा पक्षिणः केन प्रकारेण स्वनीडं प्राप्नुयुः। अर्थात भूमिः न भ्रमति। आचार्य लल्लः अस्य खण्डनं कुर्वन्ति। लल्लाचार्यः आर्यभट्टस्य शिष्यो भवेत् न वा सः ज्योतिषशास्त्रस्य अप्रतिमज्ञातम् आसीत् वा अप्रतिम ज्ञाता आसीत् नासीत् तत्र तस्य सदृशः कोऽपि। तस्य ग्रन्थः शिष्याधिवृद्धितन्त्रम् अपूर्वग्रन्थोऽस्ति। शंकर बालकृष्ण दीक्षित महोदयः एतद् ग्रन्थं धीवृद्धितन्त्रम् इति कथयति। चेत् लल्लाचार्यस्य परिचय प्रसंगे यदा विचार्यते तदा आचार्य लल्लः आत्मनः परिचये स्वयमेव कथ्यते। आसीदशेष बुध वंदित पाद पद्मस्तल्लब्धजो गुणवदग्रज वंशजन्मा शाम्बस्ततो जनि जनेक्षण कैरवेन्दु भट्टस्त्रिविक्रम इति प्रथितः पृथिव्यां। लल्लेन तस्य तनेन शशाङ्कमौलेर् शैलाधिराजतनया दैतस्य शम्भो सम्पूज्य पादयुगमार्य भटाभिधानम्। अनेन प्रकारेण सिद्धांत तुल्य फलमेतदकारी तंत्रम्। अनेन प्रकारेण तस्य संबंधे प्रतिपादितम् आचार्य लल्लेन स्वयम्। अत्र तात्पर्यमस्ति यत् लल्लः शाम्ब संज्ञकस्य ब्राह्मणस्य पौत्रः आसीत्। अस्य पितुः नाम त्रिविक्रम भट्टः आसीत्। आचार्यः लल्लः भगवतः शंकरस्य उपासकः आसीत्। सः आर्यभटं प्रति स्वीयं सम्मानं प्रकटयति। चेत् लल्लाचार्यस्य कालप्रसंगे यदा विचार्यते तदा लल्लाचार्यस्य कालविषये पंडिताः एकमताः न दृश्यन्ते। पंडित सुधाकर द्विवेदी महोदयः तम् 19,400 शकवर्षं
अभिमतः मन्यन्ते। अस्मिन् विषये प्रमाणिकम् अस्ति यत् शाके नखाब्धिरहिते शशिनोक्षदस्रे एतद् विपरीतं शङ्करबालकृष्णदीक्षितः तं ब्रह्मगुप्तस्य समकालिकं स्वीकरोति। अनेन सह षष्ठ्यधिकपञ्चशतमितशकाब्दमभितः लल्लस्य कालं स्वीकरोति। तत्र परमादीश्वरः लल्लाचार्यम् आर्यभट्टस्य अन्यतम शिष्यरूपेण स्वीकरोति। एतेषु मतेषु प्रथममतं गणिते बीजसंस्कारः दृष्ट्वा विद्वांसः न स्वीकुर्वन्ति। प्रायः विद्वांसः 500शताब्दमभितः लल्लाचार्यस्य कालं स्वीकुर्वन्ति। संक्षेपेण लल्लस्य परिचयः एवं द्रष्टुं शक्यते, अर्थात् लल्लः तस्मात् पितामहः शाम्बः, तस्य पिता त्रिविक्रमः, तस्य कालः 500शताब्दमभितः। तत्र शिष्यादिवृद्धितन्त्रे यदा विचार्यते तत्र अयमासीत् लल्लाचार्यस्य परिचयः। परन्तु यदि लल्ल विरचित शिष्यादिवृद्धितन्त्रस्य विषये यदि विचार्यते तदा आर्यभट्टीयम् आधारीकृत्य रचितोऽयं ग्रन्थः सहस्रश्लोकेषु निबद्धोऽस्ति। अस्य ग्रन्थलेखनस्य प्रयोजनम् आसीत् बीजसंस्कारैः तस्य शुद्धिः, ज्योतिषशास्त्रस्य सहजरीत्या सरलरीत्या च प्रतिपादनम् उक्तं च अस्मिन् ग्रन्थे। किं विज्ञाय शास्त्रमलमार्यभट्टप्रणीतं तन्त्राणि यद्यपि कृतानि तदीयशिष्यैः कर्मक्रमो न खलु सम्यगुदीरितस्तैः कर्म ब्रवीम्यहमतः कर्मसस्तदुक्तम्। तात्पर्यं वर्तते यत्र आर्यभट्टेन तस्य शिष्यैश्च कृतैः ग्रन्थैः विषयस्य बोधः सहजतया न भवति। अतः विषयावबोधनाय विषयस्य प्रतिपादनं विस्तरेण कर्मक्रमेण सोदाहरणश्च अस्मिन् ग्रन्थे शिष्याधिवृद्धितन्त्रे कृतमस्ति। इदमेवास्ति अस्य ग्रन्थस्य प्रणयनस्य प्रमुखं प्रयोजनम्। अत्र के च अध्यायाः सन्ति चेत् यदा विचार्यते तदा क्षेत्रेण समासेन अस्य परिचयः समागच्छते। तत्र प्रथमः गणिताध्यायः, गोलाध्यायः, तदनन्तरं मध्यमगतिवासना, तदनन्तरं भूगोलाध्यायः, तदनन्तरं ग्रहभ्रमणसंस्थानाध्यायः, तदनन्तरं भुवनकोशः, तदनन्तरं मिथ्याज्ञानाध्यायः, तदनन्तरं यन्त्राध्यायः, तदनन्तरं प्रश्नाध्यायश्च। गणिताध्याये पाठस्य विभाजनम् अधिकारपदेन प्राप्यते। अस्मिन् अध्याये 13 अधिकाराः सन्ति। ते सन्ति मध्यमाधिकारः, स्पष्टाधिकारः, त्रिप्रश्नाधिकारः, चन्द्रग्रहणाधिकारः, सूर्यग्रहणाधिकारः, पर्वसंभवाधिकारः, ग्रहोदयास्ताधिकारः, चन्द्रछाया अधिकारः, चन्द्रशृङ्गोन्नत्यधिकारः, ग्रहयुत्यधिकारः, भग्रहयुत्यधिकारः, महापाताधिकारः, उत्तराधिकारश्च। एतत् सर्वम् एवमपि ज्ञातुं शक्यते। तत्र गणिताध्याये ये च विषयाः प्रतिपादिताः सन्ति तस्यापि अध्ययनम् अस्य आलेखमाध्यमेन कर्तुं शक्यते। अन्ये अध्यायाः एवं सन्ति। गोलाध्याये छेदिकाधिकारः, गोलबन्धाधिकारः। गोलाध्याये अन्ये अध्यायाः अपि सन्ति। ते सन्ति मध्यगतिवासना, भूगोलाध्यायः, ग्रहभ्रमणसंस्थानाध्यायः, भुवनकोशः, मिथ्याज्ञानाध्यायः, यन्त्राध्यायः, प्रश्नाध्यायश्च। इत्थं ग्रन्थोऽयं ब्राह्मस्फुटसिद्धान्तगणित, अंकगणित, बीजगणितपरकाः अध्यायाः न दृश्यन्ते, किन्तु ज्योतिषपरिकविषयाणां प्रतिपादनं विस्तरेण उपलभ्यते। इदमपि तत्र विचारणीयं यत् शिष्याधिवृद्धितन्त्रे आर्यभट्टं विहाय अन्येषां प्राचीनानाम् आचार्याणाम् उल्लेखो नास्ति। तत्र आचार्यलल्लेन आर्यभट्टस्य मतं गृहीत्वा तत्र स्वकीयसिद्धान्तस्य प्रतिपादनं कृतं। तेनैवाधारेण ग्रन्थस्यास्य परिपूर्तिः भवति। तत्र चेत् सारांशिका प्रसंगे यदा विचार्यते इदमासीत् पाठस्य स्वरूपं। चेत् सारांशिका विषये विचार्यते तदा आर्यभट्टीयम् आर्यभट्टस्य सुप्रसिद्धा रचना विद्यते। कुसुमपुरेण सम्बद्धोऽयम् आचार्यः 1विंशत्यधिक 100 पद्येषु
स्वग्रन्थम् आर्यभट्टीयं रचितवान्। आर्यभट्टः गणितस्य खगोलशास्त्रस्य च निष्णात विद्वान् आसीत्। सः आर्यभट्टीये पृथिव्याः दैनिकगतिम् अक्षभ्रमणं वा पृथिव्या सूर्यस्य परिक्रमा कालगणनादिकं च प्रतिपादितवान्। गणितक्षेत्रे तेन प्रतिपादिताः वर्गमूल घनमूल पद्धतिः व्यासपरिधयोः सम्बन्धः ज्यासाधनं वर्गसमीकरणं वर्णैः अंकलेखन पद्धति विशेषतया उल्लेखनीयाः सन्ति। एवं चतुर्षु पादेषु लिखितोऽयं ग्रन्थः आर्यभट्टस्य वैदुष्यम् अद्वितीय प्रतिभां च ज्योतिषशास्त्रे खगोलशास्त्रे गणितक्षेत्रे च स्थापयति। एवं ज्योतिषक्षेत्रे आर्यभट्टीय ग्रन्थस्य सिद्धान्ते लल्लाचार्य बीज संस्कारं दत्तवान्। बीज संस्कारस्य तात्पर्यमस्ति यत् ग्रहस्य मध्यम स्थिति स्पष्ट स्थितयोः अन्तरं फल संस्कार संज्ञको भवति। तत्संयोजनाय संस्कारः बीज संस्कार शब्देन अभिहितो भवति। सः स्वग्रन्थे शिष्यादिति वृद्धिति तन्त्रे ग्रहस्य मध्यम स्थितिं स्पष्ट स्थितिं यथार्थ स्थितिं च विचार्य बीज संस्कारं कृतवान्। एवं लल्लाचार्यः आर्यभट्टीय परंपरायां समृद्धां सुसंकृतां च कृतवान्। अग्रे वक्तुं शक्यते शाहितवान् च। अनेन प्रकारेण पाठस्यास्य सारांशरूपेण अध्ययनं कर्तुं शक्यते। अनेन प्रकारेण पाठस्यास्य परिपूर्तिर्भवति इत्युक्त्वा प्रणमामि विरमामि च। जयतु संस्कृतं, जयतु भारतम्।